ಮುನಿತ್ರಯಂ ನಮಸ್ಕೃತ್ಯ ತದುಕ್ತಿಃ ಪರಿಭಾವ್ಯ ಚ ವೈಯಾಕರಣ ಸಿದ್ಧಾಂತ ಕೌಮುದೀಯಂ ವಿರಚ್ಯತೆ. ತತ್ರ ಕಿಂ ಸೂತ್ರಂ ಸಂಹಿತಾಯಾಮ್ ಇತಿ ವಾ ಸಂಹಿತಾಯಾಮ್ ನೈವ ಆಂಗ್ಮಾಂಗೋಶ್ಚ ಆಂಗ್ಮಾಂಗೋಶ್ಚ ಇತಿ ಭವತು ಭವತು ಪುನರೇಕವಾರಂ ಅನೂದ್ಯಾಹಂ ವದಾಮಿ. ಸಂಹಿತಾಯಾಮ್ ಇತ್ಯಸ್ತಿ. ಸಂಹಿತಾಯಾಮ್ ಇತ್ಯಧಿಕೃತ್ಯ ಅರ್ಥಾತ್ ಷಡ್ವಿಧೇಷು ಸೂತ್ರೇಷು ಇದಂ ಸೂತ್ರಂ ಅಧಿಕಾರಸೂತ್ರಮಿತಿ ಕಥ್ಯತೆ. ಸಂಹಿತಾಯಾಮ್ ಇತಿ ಸಪ್ತಮ್ಯಾಃ ಏಕವಚನಂ ವರ್ತತೆ. ಇದಂ ಸೂತ್ರಂ ಕಿಯತ್ಪರ್ಯಂತಂ ಅಧಿಕಾರಸೂತ್ರಂ ಭವತಿ ಇತ್ಯುಕ್ತೆ ಅಗ್ರೆ ಅನುದಾತ್ತಂ ಪದಮೇಕವರ್ಜಂ ಇತಿ ಸೂತ್ರಪರ್ಯಂತಂ ಅಸ್ಯ ಅಧಿಕಾರಃ ವರ್ತತೆ. ಅತ್ರ ಸಂಹಿತಾಯಾಮ್ ಇತಿ ಸಪ್ತಮಿ ವರ್ತತೆ, ವಿಷಯತಾಯಾಮ್ ವರ್ತತೆ, ಅರ್ಥಾತ್ ಸಂಹಿತಾಯಾಮ್ ವಿಷಯೇ ಇತಿ ಭವತಿ. ತಥಾ ಚ ಅತ್ರ ಸಂಹಿತಾ ನಾಮ ಪೂರ್ವಮೇವ ಉಕ್ತವಂತಃ. ಕಿಮಿತಿ ಸಂಹಿತಾ ಇತ್ಯುಕ್ತೆ ಸಂಹಿತಾ ಸಂಜ್ಞಾವಿಧಾಯಕಂ ಸೂತ್ರಂ ಕಿಂ ಪರಸ್ಸನ್ನಿಕರ್ಷ ಸಂಹಿತಾ ಇತ್ಯಸ್ತಿ. ತಥಾ ಚ ತತ್ರ ಸನ್ನಿಕರ್ಷಃ ನಾಮ कीदृशः ಏಕವರ್ಣ ಉಚ್ಚಾರಣಾನಂತರಂ ಅಪರವರ್ಣೋಚ್ಚಾರಣೆ ಯಾವಾನ್ ಕಾಲವಿಲಂಬಃ ಸ್ವಾಭಾವಿಕಃ ಸ ಏವ ಸ್ವಾರಸಿಕ ಅರ್ಧಮಾತ್ರಾಕಾಲಃ ಇತ್ಯುಚ್ಯತೆ. ಸ್ವಾರಸಿಕ ಅರ್ಧಮಾತ್ರಾಕಾಲಃ ತಥಾ ಚ ಸ್ವಾರಸಿಕ ಅರ್ಧಮಾತ್ರಾಕಾಲೆ ಸಂಹಿತಾ ಭವತಿ ಇತ್ಯಭಿಪ್ರಾಯಃ. एवम् अस्य सूत्रस्य अभिप्रायः. एवम् अनन्तरं किं वर्तते, छे चा इति खलु, छे चा इति. आम्, इदमपि षड्विधसूत्रेषु विधिसूत्रमिति कथ्यते. छे इति सप्तम्यन्तं पदं एवं इति इति छे चा इत्यस्ति. चा इति तु अव्ययपदं वर्तते. अत्र ह्रस्वस्य पिति कृति तुक् इति सूत्रेण अत्र ह्रस्वस्य तुक् इति ह्रस्वस्य तुग् इति च अनुवर्तते. तथा च संहितायाम् इति अधिक्रियते, अधिकारः वर्तते. तदा अर्थः एवं भवति, ह्रस्वस्य छे परे तुगागमः स्यात् संहितायाम् इति. छे इत्यत्र छे इत्यस्ति खलु. छे इत्यत्र यद्यपि छकारः अर्थात् छा इति शब्दः, छा इति शब्दः इत्युक्ते अकारान्तः च शब्दः सः. अकारान्तः च शब्दः वर्तते इति कृत्वा अत्र अकारविशिष्टचकारः एव ग्राह्यः इति नास्ति नियमः. तत्र अकारः उच्चारणार्थः केवलः, न तु तत्र प्रयोजनार्थः. अर्थात् तुकि चकार मात्रं निमित्तं, न तु अकार विशिष्टचकारः इत्यभिप्रायः. यदि अकार विशिष्टचकारः इति स्वीक्रियते तर्हि अच्छिन्नम् इत्यत्र अचिन्नम् इत्यस्ति. अचिन्नं, तत्र छिन्नम् इत्यत्र चकारात् परे इकारः वर्तते. अतः अकार विशिष्टचकारः नास्ति इति कृत्वा तत्र तुगागमः न स्यात्. परन्तु तत्रापि तुगागमः इष्यते. अतः तत्र तुगागमस्य करणीयत्वात् अकारविशिष्टचकारः इति न स्वीकरणीयः, अपि तु केवलं तुगागमे चकारमात्रं निमित्तम् इति स्वीकरणीयं. तथा च तस्य उदाहरणं भवति स्वस्य छाया स्वच्छाया इति. तत्र स्वच्छाया इत्यस्ति. अत्र षष्ठीसमासः. स्वच्छाया इत्यवस्थायां तत्र तुगागमः भवति. आद्यन्तौ टकितौ इति सूत्रसहकारेण छेच इति सूत्रेण तुगागमे अनुबन्धलोपे तुक् इत्यत्र ककारस्य एवं उकारस्य उच्चारणं तथा च अनुबन्धलोपे कृते तत्र तुगागमः भवति छकारस्य. छकारस्य तुगागमः इत्युक्ते कित्वात् आदौ भवति, चकाराद् आदौ भवति. तदा स्वथ छाया इति भवति. स्वथ छाया इत्यवस्थायाम् अत्र स्तोश्चुनाश्चुः इत्यनेन ष्टुत्वे प्राप्ते
तत्र चुत्वस्य असिद्धत्वात् जलां जशोन्ते इति सूत्रेण जष्ट्वेन तकारस्य स्थाने दकारः भवति। दकारे भवति दकारः भवति चेत् स्वद् छाया इति भवति। स्वद् छाया इति जाते चुत्वेन दकारस्य स्थाने जकारे कृते स्वज् छाया इति भवति। अनन्तरं खरिचा इति सूत्रेण जस्य चर्त्वे कृते स्वच्छाया इति रूपं सिद्ध्यति इत्यर्थः। अत्र स्वच्छाया इत्यवस्थायां तत्र अनेन सूत्रेण चोक्कुः इत्यस्ति सूत्रं। चोः कुः इति तत्र चवर्गस्य कवर्गः भवति इत्युक्ते तत्र कः अनेन सूत्रेण चुत्वम् आगतम् इति चोक्कुः इति सूत्रं न जानाति, अर्थात् चुत्वस्य असिद्धत्वात् कुत्वं न भवति इत्यभिप्रायः। अनन्तरं किं सूत्रं विद्यते? आङ्माङ्गोष्ठ इति सूत्रम्। एवम् आङ्माङ्गोष्ठ इदमपि षड्विधसूत्रेषु विधिसूत्रम् इति कथ्यते। अनेनापि सूत्रेण तुगागमः एव विधीयते। आङ्माङ्गोः इति षष्ट्याः द्विवचनम्। आङ्माङ्गोः च इत्यस्ति, च इति अव्ययपदं वर्तते। एवञ्च द्विपदं सूत्रमिदं, द्विपदं सूत्रम्। अनन्तरं छे इति छे च इति सूत्रात् छे इति ह्रस्वस्य पिति कृति तुक् इति तुग् इति च अनुवर्तते। तथा च एतयोः छे परे तुक् स्यात् इति सूत्रार्थः सम्पद्यते। एतयोः इत्युक्ते आङ्माङ्गोः परे, आङ्माङ्गोः छे परे तुगागमः स्यात् इति सूत्रार्थः भवति। एवञ्च तत्र उदाहरणं भवति तत्र उदाहरणं किं वर्तते? आच्छादयति इति वा? एवम् आच्छादयति इति। आच्छादयति इत्यत्र आङ् इति उपसर्गः, छादयति इत्यत्र तावत् चकारः वर्तते, चकारः महाप्राण। तथा च छस्य परकत्वेन विद्यमानत्वात् आङ्गः तुगागमः भवति, न तु चकारस्य भवति। इदानीम् आङ्गः भवति, आङ्माङ्गोः इत्युक्तत्वात् आङ्गः तुगागमः भवति। तदा आङ्गः तुगागमे कृते किं भवति? आद्यन्तौ टकितौ इति सूत्रसहायेन परे भवति, परे भवति, अर्थात् आङ्गः परे भवति। तदा आत् छिद्यति इति, आत् चादयति इति। आत् चादयति तत्र चुत्वम् आगत्य आच्छादयति इति रूपं भवति। तथा च आच्छादयति एवमेव माच्छिदत् इति रूपं भवति। माच्छिदत् इत्यस्ति, मा इति छिदत् इति। मा इति तावत् अव्ययपदं वर्तते, अव्ययपदम्। आङ् इति सोऽपि निपातः, तत्र पूर्वमेव उक्तवन्तः उपसर्गः इति क्रियायोगे। तथा च आङ्माङ्गो, अत्र अयं विशेषः विद्यते। अत्र माङ् इति द्विविधं मिलति, द्वैविध्यं वर्तते। अत्र निषेधार्थक अव्ययरूपं माङ् इत्यस्ति। एवमेव कश्चन धातुः अपि माङ् माने इति कश्चन धातुरपि धातुरूपञ्च एवं वर्तते। तत्र कः स्वीकरणीयः? माङ् इति अव्ययं स्वीकरणीयं वा अथवा माङ्माने इति धातुः स्वीकरणीयः वा इति प्रश्ने तत्र वदति भोः कश्चन नियमः वर्तते। कः नियमः इत्युक्ते सहचरित असहचरितयोः सहचरितस्यैव ग्रहणम् इति कश्चन नियमः। कः नियमः? सहचरित असहचरितयोः सहचरितस्यैव ग्रहणम् इति। सहचरित असहचरितयोः अर्थात् सहचरितपदयोः मध्ये सहचरितयोः सहचरितस्यैव ग्रहणम्। अर्थात् इदानीं पश्यतु, अत्र किं भवति इत्युक्ते, श्रूयते वा? तत्र किं भवति इत्युक्ते तत्र आङ् इति अव्ययं वर्तते। आङ् इति अव्ययं,
एवमेव माङ् इत्यपि अव्ययं वर्तते। माङ्माने इति धातुः, तथा च आङ् इति अव्ययपदेन सहचरितत्वात् माङ् इत्यपि अव्ययमेव स्वीक्रियते, न तु धातुः स्वीक्रियते। अवगतं वा? तथा च तत्र किं भवति इत्युक्ते तत्र आङ् इत्यनेन आङ् इति अव्ययसहचरितत्वात् माङ् इत्यपि अव्ययमेव स्वीक्रियते, न तु तत्र माङ् माने इति धातुः स्वीक्रियते। तत्र माङ् तत्र यदि तेन माङ् धातोः अपि यदि स्वीकरणं कुर्मः तर्हि माङ् इति धातुः वर्तते। माङ् इति धातुः वर्तते चेत् मा इत्यस्य क्विप् प्रत्ययः भवति। क्विप् प्रत्ययः, क्विप् प्रत्यये सति क्विप् इत्यत्र किमपि न शिष्यते, क्विप् सर्वमपि गच्छति। क्विप् इत्यत्र इकारः उच्चारणार्थः, पकारः अनुबन्धेन लोपः भवति। एवमेव तत्र ककारस्य लशक्वतद्धिते इति लोपः भवति, वकारस्य वीरपृक्तस्य इति लोपः भवति, तथा च किमपि न भवति तत्र। परन्तु मा इति तदा तद्धितान्तः भवति, कृदन्तः भवति, कृदन्तः मा इति। तथा च तत्र समासे मा छेद इति पदेन समासः भवति, मा छेद इति। अत्र तावत् आङ्माङ्गोश्च इत्यनेन तुगागमः न भवति। तत्र मा छेद इत्यत्र मा छेद इत्येव भवति। तत्र कुतः? माङ् इति धातुः वर्तते, न तु माङ् इति अव्ययं वर्तते। अतः मा छेदः इत्यत्र मा छेदः इत्येव भवति, धातोः सकाशात् विद्यमानत्व धातोः सहचरितत्वात्। अतः तत्र माङ् इत्युक्ते अव्यय एव स्वीकरणीयः इत्यभिप्रायः। अवगतं वा? आम्। अनन्तरं सूत्रं विद्यते दीर्घात् इति, तदेव खलु? एतत् सूत्रम् आङ्माङ्गोश्च इति सूत्रं तत्र पदान्ताद्वा इति अग्रे सूत्रम् आगच्छति, तस्य अपवादसूत्रं विद्यते। यद्यपि पदान्ताद्वा इत्यत्र अनेन सूत्रेण तत्र विकल्पेन भवति तुगागमः, परन्तु आङ् एवं माङ् भवति चेत् तत्र नित्यतया तुगागमः भवति इति पदान्ताद्वा इति सूत्रस्य विकल्पस्य अपवादः इति। एवम् अनन्तरं भवति सूत्रं दीर्घात् इति। दीर्घात् छेपरे तुगागमः स्यात् इति। दीर्घात् छेपरे तुगागमः इति यदि तत्र पश्यतु, दीर्घात् छेपरे तुगागमः इत्यस्ति, तत्र दीर्घात् इति पञ्चमी वर्तते। अत्रापि तत्र दीर्घात् इत्यस्य दीर्घात् परे, अर्थात् अत्र किं भवति, यदा तावत् दीर्घादित्यस्ति छे इति अनुवर्तते, तथा च छे परे तुगागमः इति तत्र छे इत्यत्र सप्तमी वर्तते। एवमेव दीर्घात् इत्यत्र पञ्चमी वर्तते, तथा च यत्र पञ्चमी एवं सप्तमी अपि उभावपि तत्र भवतः, तदा किं भवति, उभयनिर्देशे कश्चन नियमः वर्तते खलु? तत्र उभयनिर्देशे पञ्चमी निर्देशो बलीयान् इत्यस्ति। पञ्चमी निर्देशः एव बलीयान् भवति, तथा च उभयनिर्देशे पञ्चमी निर्देशः बलीयान् इत्युक्ते दीर्घात् परे विद्यमान चकारस्य तुगागमः इति भवति। एवं सति तर्हि किं भवति, दीर्घात् परे विद्यमान चकारस्य तुगागमः भवति चेत् तदा तस्य उदाहरणं वर्तते, पश्यन्तु, छेच्छिद्यते इति। छेच्छिद्यते इति, छे इत्यत्र छे इति दीर्घः वर्तते, चकारोत्तर एकारः, छिद्यते इत्यत्र छकारः वर्तते, तथा च दीर्घात् परे विद्यमान चकारस्य तुगागमः इति यदि वदामः, ततश्च किं स्यात्, छिदिधातोः तत्र छेच्छिद्यते इति, छिद्यते इति रूपं भवति।
छिद्यते इति रूपानन्तरं छे इत्यस्ति तत्र यद्यपि छे छिद्यते इति रूपं कथं भवति इत्युक्ते छिदि धातुः वर्तते छिदि धातोः तावत् यङ् प्रत्ययः भवति यङ् प्रत्यये कृते तत्र द्वित्वं भवति द्वित्वे सति तत्र हलादिशेषे अभ्यासे चर्चा इत्यादि कृत्वा छेच्छिद्यते इति रूपं भवति तदा छेच्छिद्यते इत्यवस्थायां चकारस्य यदि तुगागमः क्रियते चकारात् परे महाप्राणचकारः वर्तते खलु तस्मात् परे तुगागमः भवति तथा च किं स्यात् तदा चे ची त इति मध्ये त द्यते इति भवति छेच्छिद्यते छीद्यते इति भवति तदा यदि तुगागमः तत्र भवति चेत् अनन्तरं किं भवति तत्र तस्य तुकः ष्टुत्वेन चकारः भवति चकारे कृते पुरः चकारः वर्तते खलु महाप्राणचकारः महाप्राणचकारस्य चकार अल्पप्राणचकारस्य परत्वेन विद्यमानत्वात् अत्र खरिच इति सूत्रेण चर्त्वं भवति अर्थात् महाप्राणचकारस्य अल्पप्राणचकारः भवति तथा च तत्र महाप्राणचकारस्य श्रवणमेव न स्यात् चेच्छिद्यते इति अल्पप्राणस्यैव श्रवणं स्यात् अतः किं क्रियते इति चेत् अत्र दीर्घात् इति पञ्चमी सत्वे अपि अत्र किं क्रियते दीर्घादित्यवस्थायामपि पञ्चमी सत्वेपि अत्र अयं नियमः उभयनिर्देशे पञ्चमी निर्देशो बलीयान् इति नियमः न स्वीक्रियते अत्र अपि तु छेपरे तुगागमः इत्युक्ते अत्र दीर्घस्य तुगागमः इति वदामः अर्थात् दीर्घादिति पञ्चमी वर्तते षष्ट्याः अर्थः एव स्वीक्रियते अत्र भोः तत्कथं ज्ञायते इति चेत् तत्र भाष्यकारः सेनासुराच्छाया इति अग्रिमसूत्रे एतत् सूत्रादनन्तरं विद्यते सूत्रं पदान्ताद्वा इति पदान्ताद्वा इत्यस्य उदाहरणकाले भाष्यकारः इदम् उदाहरणं व्याख्यानं कृतवान् सेनासुराच्छाया इति सुराच्छाया इत्यत्र सुरा इति दीर्घः वर्तते छाया इति तत्र चकारः वर्तते अत्रापि पदान्तात् इत्यत्र पदान्तादिति वर्तते तत्र किं कृतवान् सुराच्छाया इत्यत्र छेपरे तुगागमः इत्युक्ते चकारस्य यदि तुगागमः भवति चेत् चकारस्य तदा तत्र किं स्यात् चकाराद् अनन्तरं तत्र अल्पप्राणचकारस्य श्रवणं स्यात् एवमेव चर्त्वेन महाप्राणस्य अल्पप्राणः स्यात् परन्तु तथा न कृतवान् भाष्यकारः अनेन ज्ञापनेन ज्ञायते अस्माभिः अत्र चकारस्यैव चकारस्य तुगागमः न भवति अपि तु दीर्घस्य तुगागमः भवति इति अवगतं वा तथा च तत्र अत्रापि दीर्घस्य इति अर्थात् अत्र षष्ठी स्वीकरणीया तदेव वक्ति तत्र पठामि पश्यतु दीर्घात् छेपरे तुक् स्यात् दीर्घस्य अयं तुक् न तु छस्य चकारस्य न कुतः तत् कथं ज्ञायते इति चेत् सेनासुराच्छाया इति ज्ञापकात् एवं ज्ञापकसूत्रं वर्तते अतः ज्ञायते इत्यर्थः एवं अनन्तरं सूत्रं विद्यते पदान्ताद्वा दीर्घात् पदान्तात् छेपरे तुग्वा स्यात् इति यदि दीर्घः भवति पदान्तः भवति चेत् तदा तुगागमः विकल्पेन भवति इति अस्य सूत्रस्य अभिप्रायः एवम् अवगतं वा तथा च पदान्ताद्वा षड्विधसूत्रेषु इदमपि सूत्रं विधिसूत्रम् इति कथ्यते अनेन तुगागमः एव विधीयते अर्थात् अत्र दीर्घात् इति सूत्रात् दीर्घादित्यनुवर्तते छे च इति सूत्रात् छे इति ह्रस्वस्य पिति कृति तुक् इति तुगागमः इति च अनुवर्तते तदा च पदान्तात् इति पञ्चम्यन्तं
वा इति अव्ययपदम् एवञ्च द्विपदं सूत्रं वर्तते। दीर्घात् पदान्तात् छे परे तुग् वा स्यात् इत्यर्थः। अत्र किं भवति? उदाहरणं लक्ष्मीछाया इत्यस्ति। लक्ष्मीछाया इति अत्र यद्यपि दीर्घात् इति सूत्रेण नित्यतया तुगागमे प्राप्ते तं प्रबाद्य बाधित्वा पदान्ताद्वा इत्यनेन विकल्पेन तुगागमः विधीयते। तथा च लक्ष्मी छाया इत्यत्र दीर्घात् पदान्तादित्युक्ते दीर्घस्य पदस्य इत्यर्थः। तथा च पदस्यैव भवति लक्ष्मी इत्यत्र ईकारस्य तुगागमः भवति। तथा च तत्र आद्यन्तौ टकितौ इति सूत्रसहायेन परे भवति लक्ष्मीत् छाया इति भवति। तदा जष्ट्वम् अनन्तरं श्चुत्वं चर्त्वञ्च कृते लक्ष्मीछाया इति रूपं सिद्ध्यति इत्यभिप्रायः। अवगतं वा? तथा च अत्र एवं इदानीम् इति हल् सन्धि प्रकरणं तावदेव खलु? तत्र तुगागमः विकल्पः, अतः यदि तुगागमः न भवति तदा लक्ष्मीछाया इत्येव। यदा तुगागमः भवति लक्ष्मीछाया इति रूपं भवति। एतावत् अद्य अलं। श्वः आरभ्य विसर्गसन्धिः पाठनीयः। विसर्गसन्धिः तत्र विसर्गसन्धौ